प्रभु नंद कुमारो मे स्वामिनी वृषभानुजा कृतार्थोऽहं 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 न संशयः। ओम नमो भगवते वासुदेवाय। चतुर्थस्कन्धः प्रथमोऽध्यायः। मैत्रेय उवाच मनोस्तु शतरूपायां त्रिस्रः कन्याश्च जग्निरे आकूतिर्देवहूतिश्च प्रसूतिरिति विश्रुतः। आकूतिं रुचये प्रादादपि भ्रातृमतिं नृपः पुत्रिका धर्ममाश्रित्य शतरूपानुमोदितः। प्रजापतिः स भगवान् रुचिस्तस्यामजीजनत् मिथुनं ब्रह्मवर्चस्वी परमेण समाधिना। यस्तयोः पुरुषः साक्षात् विष्णुर्यज्ञस्वरूपधृक् या स्त्री सा दक्षिणा भूतेरंशभूता न पायिनी। आनिन्ये स्वगृहं पुत्र्याः पुत्रं विततरोचसं स्वायंभुवो मुदा युक्तो रुचिर्जग्राह दक्षिणाम्। तां कामयानां भगवानुवाह यजुषां पतिः तुष्टायां तोषमापन्नो जनयद्वादशात्मजान्। तोषः प्रतोषः सन्तोषो भद्रः शान्तिरेडस्पतिः इद्मः कविर्विभुः स्वन्ः सुदेवो रोचनो द्विषाट्। तुषिता नाम ते देवा आसन् स्वायंभुवान्तरे मरीचिमिश्रा ऋषयो यज्ञः सुरगणेश्वरः। प्रियव्रतोत्तानपादौ मनुपुत्रौ महौजसौ तत्पुत्रपौत्रनत्रप्लाम् अनुवृत्तं तदन्तरम्। देवहूतिमदात्तात कर्दमायात्मजां मनुः तत्सम्बन्धिसुतप्रायं भवता गदतो मम। दक्षाय ब्रह्मपुत्राय प्रसूतिं भगवान् मनुः प्रायच्छद्यत्कृतः सर्गस्त्रिलोक्यां विततो महान्। यः कर्दमसुतः प्रोक्ता नवब्रह्मर्षिपत्न्यः तासां प्रसूतिप्रसवं प्रोच्यमानं निबोध मे। पत्नी मरीचेस्तु कला शुशुभे कर्दमात्मजा कश्यपं पूर्ण्यमानं च ययोरापूरितं जगत्। पूर्णमाशूतविरजं विश्वगं च परन्तप देवकुल्यां हरिः पाद शौचाध्याभूत्सरिद्दिवः। अत्रेः पत्न्यनसूयात्रीन् यज्ञेषु यशसः सुतान् दत्तं दुर्वाससं सोमम् आत्मेश ब्रह्मसंभवान्। विदुर उवाच अत्रिर्गृहे सुरश्रेष्ठः स्थित्युत्पत्यन्तहेतवः किञ्चिच्चिकीर्षवो जाता एतदाख्याहि मे गुरो। मैत्रेय उवाच ब्राह्मणानोदितः स्रष्टा अत्रिर्ब्रह्मविदां वरः सह पत्न्या यया वृक्षं कुलाद्रिं तपसि स्थितः। तस्मिन् प्रसूनस्तबक पलाशाशोककानने वार्भिः स्रवद्भिरुदृष्टे निर्विन्ध्यायाः समन्ततः। प्राणायामेन संयम्य मनोवर्षशतं मुनिः आतिष्ठदेकपादेन निर्द्वन्द्वो निलभोजनः। शरणं तं प्रपद्येऽहं य एव जगदीश्वरः प्रजामात्मशमां मह्यं प्रियच्छत्विति चिन्तयन्। तप्यमानं त्रिभुवनं प्राणायामैधसाग्निना
निर्गतेन मुनिर्मूर्ध्न समीक्ष्य प्रभवस्त्रयः। अप्सरो मुनिगन्धर्व सिद्धविद्याधरोरगैः वितायमान यशसास्तदाश्रमपदं ययुः। तत्प्रादुर्भावसंयोग विद्योतितमना मुनिः उत्तिष्ठन्नेकपादेन ददर्श विबुदर्शभान्। प्रणम्य दण्डवद्भूमा वुपतस्थैर्हणाञ्जलिः वृषहंस स्वपर्णस्थान् स्वहि स्वैश्चिह्नैश्च चिह्नितान्। कृपावलोकेन हसद्वदनेनोपलम्भितान् तद्रोचसा प्रतिहते निमील्य मुनिरक्षिणी। चेतस्तत्प्रवणं युञ्जन् नस्तावीत्सहताञ्जलिः श्लक्ष्णया सूक्तया वाचा सर्वलोकगरीयशः। अत्रिरुवाच विश्वोद्भवस्थितिलये सुविभज्यमानैर्मायागुणैरनुयुगं विगृहीतदेहा ते ब्रह्म विष्णुगिरिशः प्रणतोऽस्म्यहं वः। तेभ्यः क एव भवतां म इहोपहूत एको मयेह भगवान् विविध प्रधानैश्चित्तीकृत प्रजननाय कथं नु यूयम् अत्रागतास्तनुभृतां मनसोऽपि दूराद् ब्रूत प्रसीदत महानिह विस्मयो मे। मैत्रेय उवाच इति तस्य वचः श्रुत्वा त्र्यस्ते विबुधर्षभः प्रत्याहुश्लक्ष्णया वाचा प्रहस्य तं ऋषिं प्रभो। देवा ऊचुः यथा कृतस्ते संकल्पो भाव्यं तेनैव नान्यथा सत्संकल्पस्य ते ब्रह्मन् यद्वै ध्यायते ते वयम्। अथास्मदंसभूतास्ते आत्मजालोकविश्रुतः भवितारोऽङ्गभद्रं ते विस्त्रप्स्यन्ति च ते यशः। एवं कामवरं दत्त्वा प्रतिजग्मुः सुरेश्वरः सभाजितास्तयो सम्यग् दम्पत्युर्मिषतोस्ततः। सोमो भूद्ब्रह्मणोऽंशेन दत्तो विष्णोस्तु योगवित् दुर्वासः शङ्करस्यांशो निबोधाङ्गिरसः प्रजः। श्रद्धा त्वङ्गिरसः पत्नी चतस्रो सूतकन्यकः सिनीवाली कुहूराका चतुर्थ्यनुमतिस्तथा। तत्पुत्रावपरावस्तां ख्यातौ स्वारोचषेन्तरे उतथ्यो भगवान् साक्षात् ब्रह्मिष्ठश्च बृहस्पतिः। पुलस्त्यो जनयत्पत्न्याम् अगस्त्यं च हविर्भुवि शून्यजन्मनिदह्नाग्निर्विस्रवाश्च महातपः। तस्य यक्षपतिर्देवः कुबेरस्त्विड्विडासुतः रावणः कुम्भकर्णश्च तथान्यस्यां विभीषणः। पुलहस्य गतिर्भार्यां त्रीन् सूतसतीसुतान् कर्मश्रेष्ठं वरीयांसं सहिष्णुं च महामते। क्रतोरपि क्रिया भार्या वालखिल्यानुसूयत ऋषीन् षष्टिसहस्राणि ज्वलतो ब्रह्म तेजसा। ऊर्जायां जग्निरे पुत्रा वसिष्ठस्य परन्तप चित्रकेतुप्रधानास्ते सप्त ब्रह्मर्षयो मलः। चित्रकेतुः सुरोचिश्च विरजामित्र एव च उल्बणो वसुभृद्ध्यानो ध्युमांशक्त्यादयो परे। चित्तिस्त्वथर्वणः पत्नी लेभे पुत्रं धृतव्रतं
दध्यञ्चमस्वशिरसं भृगोर्वंशं निबोध मे। भृगुख्यात्यां महाभागः पत्न्यां पुत्रान् जीजनत् धातारं च विधातारं श्रियं च भगवत्पराम्। आयतिं नियतिं चैव सुते मेरुस्तयोरदात् ताभ्यां तयोर्भवतां मृकण्डः प्राण एव च। मार्कण्डेयो मृकण्डस्य प्राणाद्वेदशिरा मुनिः कविश्च भार्गवो यस्य भगवान् उशनासुतः। त एते मुनयः छत्तर्लोकान् सर्गैर्भावयन् एष करदमदोहित्र सन्तानः कथितस्तव। शृण्वतः श्रद्दधानस्य सद्यः पापहरः परः प्रसूतिं मानवीं दच्छ उपये मे यजात्मजः। तस्यां ससर्ज दुहित्रः षोडशामललोचनः। त्रयोदशादाद्धर्माय तथैकामग्नये विभुः पितृभ्य एकां युक्तेभ्यो भवायैकां भवच्छिदे। श्रद्धा मैत्री दया शान्तिस्तुष्टिः पुष्टिः क्रियोन्नतिः बुद्धिर्मेधा तितिक्षा ह्रीर्मूर्तिर्धर्मस्य पत्न्यः। श्रद्धा शूतशुभं मैत्री प्रसादामभयं दया शान्तिः सुखं मुदं तुष्टिः स्मयं पुष्टिरसूयत। योगं क्रियोन्नतिर्दर्पम् अर्थं बुद्धिरसूयत। मेधा स्मृतिं तितिक्षा तु क्षेमं ह्रीप्रश्रयं सुतम्। मूर्ति सर्वगुणोत्पत्तिर्नरनारायणावृषि ययोर्जन्मन्यदो विश्वमभ्यनन्दत् सुनिर्वृतं। मनांसिककुभो वातः प्रसेदुः सरितोद्रयः। दिव्यवाद्यन्ततूर्याणि पेतुः कुसुमवृष्टयः मुनयस्तुष्टवुस्तुष्टा जुगुर्गन्धर्वकिन्नरः। नृत्यन्ति स्म स्त्रियो देव्यः आसीत् परममङ्गलं देवा ब्रह्मादयः सर्वे उपतस्थुरविष्टवैः। देवाऊचुः यो मायया विरचितं निजयात्मनीदं खेरूपभेदमिव तत्प्रतिचक्षणाय। एतेन धर्मसदने ऋषिमूर्तिनाद्य प्रादोश्चकार पुरुषाय नमः परस्मै। सोऽयं स्थितिव्यतिकरोपशमाय सृष्टान् सत्त्वेन नः सुरगणाननुमेय तत्त्वः। दृश्याददभ्रकरुणेन विलोकनेन यश्रीनिकेतममलं क्षिपतारविन्दम्। एवं सुरगणैस्तात भगवन्तावविष्टुतौ लब्ध्वावलोकैर्ययतुरर्चितौ गन्धमादनम्। ताविमौ वै भगवतो हरेरंसा विहागतौ भारव्ययाय च भुवः कृष्णौ यदुकुरुद्वहौ। स्वाहाभिमानिनश्चाग्निरात्मजा स्त्री न जीजनत् पावकं पवमानं च शुचिं च हुतभोजनम्। तेभ्योऽग्नयः समभवन् चत्वारिंशच्च पञ्च च त एवैकोनपञ्चाशत् साकं पितृपितामहये। वैतानिके कर्मणि यन्नामभिर्ब्रह्मवादिभिः आग्नेय्य इष्टयो यज्ञे निरूप्यन्तेऽग्नयस्तु ते। अग्निष्वातावरिहिखदः सौम्यः पितर आज्यपः साग्नयो नग्नयस्तेषां पत्नी दाक्षायणी स्वधा। तेभ्यो ददारत् कन्ये द्वे वयुनां धारिणीं स्वधा
उभे ते ब्रह्मवादिन्यौ ज्ञानविज्ञानपारगे भवस्य पत्नी तु सती भवं देवमनुव्रता आत्मनः सदृशं पुत्रं न लेभे गुणशीलतः पितर्य प्रतिरूपे स्वे भवाया नागसेरुषा अप्रौढेवात्मनात्मानम् अजहाद्योग संयुता। इति जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे विदुरमैत्रेय संवादे प्रथमोत्सवः श्रीकृष्णार्पणम् अस्तु।